ॐ श्री परमात्मने नमः अकलदाय शोध्यायः भक्तियोगः अर्जुन उवाच एवं सततयुक्ताये भक्ता स्वां परि उपासते ये जाबच्छरमौ व्यक्तं तेषां के योगवित्तमाः श्री भगवान् उवाच मय्या वेशमनो ये मा नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमामताः ये त्वक्षरमनिर्देशम् आव्यक्तं परि उपासते सर्वक्षगमचिन्त्यं च कूटस्थम् अचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्रसमभूतयः ते प्राप्नुवन्ति मामेव सर्वभूत इति यताः क्लेशोऽधिकतरस्तेषाम् आव्यक्ता छत्रचेतसा आव्यक्ता हि गणैर्दर्कं रेगवद्धिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामगं समुद्गर्ता प्रीत्युसंसारसादरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसां मय्येव मन आदस्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयः अत चित्तं समातातुं न शक्नोषि मयि स्थिनम् अभ्यासयोगेन ततो मामिं क्षाप्तुं धनंशय अभ्यासेभ्य समर्दोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि राधे कृष्ण थैंक यू.